श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं ईशशक्त्यै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दम् 6 अध्याயம் 7 குற்றம் செய்த நெஞ்சம். ओं नमः चण्डिकायै व्यासोवाच हततं पतितं दृष्ट्वा विष्णुपुरीं ययौ मनसा शङ्गमानस्तु तस्य हत्या कृतं भयम् इन्द्रोऽपि भयसंत्रस्तो भययाविन्द्रपुरीं ततः मुनयो भयसंविघ्नाः भवन्निगतेरिभौ किमस्माभिः कृतं पापं यदसौ वञ्चितः किल मुनिशब्दो वृथा जातः सुरेशस्य च सङ्गमात् अस्माकं वचनाद्वृत्रो विश्वासमागमत् किल विश्वासघातिनः सङ्घात् वयं विश्वासघातकाः। दिगियं ममता पापं मूलमेव मनर्थकृत् यतस्माभिश्चलं कृत्वा शपथैर्वाञ्छितोऽसुरः मन्त्रकृद्बुद्धिदाता च प्रेरक पापकारिणां पापपाक्ष भवेन्नूनं पक्षकर्ता तथैव च विष्णुना विकृतं पापं यमवाप्तवान् वज्रं प्रविश्य येनासौ पातितः सत्त्वमूर्तिना नूनं स्वार्थपरप्राणी न पापात्रासमनुष्यमश्नुते हरिणा हरिसङ्गेन सर्वथा दुष्कृतं कृतं द्वावेव पदार्थानां द्वावेव निधनं गतो प्रथमश्च तुरीयश्च यौ मुनयोऽपि मनस्तापमेवं कृत्वा पुनः पुनः जग्मस्वानाश्रमानेव विमनस्काहतोद्यमान् आह त्वट्टातु निहतं धृत्वा पुत्रमिन्द्रेण भारत रुरोध दुःखसन्तप्तो निर्वेदमगमत् पुनः यत्रासौ पतितस्तत्र गत्वा वीक्ष्य तदा गतं संस्कारं कारयामास विधिवत् पारलौकिकं स्नात्वास्य सलिलं दत्त्वा कृत्वा चैवर्ध्वदैहिकं शशापेन्द्रं सशोकार्तः पापिष्टं मित्रघातकं यथा मे निगतः पुत्रप्रलोभ्य शपथैर्भृशं तदेन्द्रोऽपि महद्दुःखं प्राप्नोतु विधिनिर्मितम् इति शब्दो सुरेशानां त्वट्ट जनमेजयोवाच हत्वा त्वाष्ट्रं सुरेशोऽथ कामवस्थामवाप्तवान् सुखं वा दुःखमेवाग्रे तन्मे ब्रूहि पितामह व्यासोवाच किं पृच्छसि महाभागं सन्देहः कीदृशास्तव अवश्यमेव भोक्तव्यं कृतं कर्म शुभाशुभं बलिष्ठैः दुर्बलैर्वापि स्वल्पं वा बहु वा कृतं सर्वदैव हि भोक्तव्यं सदैवासुरमानुषैः शक्रायेत्तं मतिर्दत्ता हरिणा वृत्रघातिने प्रविष्टोत भविं विष्णुः सहाय प्रत्यपद्यत न चापति साहायोऽभूत् वसुदेव कथञ्जन समये स्वजनः सर्वः संसारेऽस्मिन् नराधिपदैवे सेवको वापि मित्रं वा पुत्रश्चैव ततो रसः प्रतिकूले गते दैवे न गोप्येति सहायतां भोक्ता पापस्य पुण्यस्य कर्ता भवति सर्वथा वृत्रं हत्वा गता सर्वे निस्तेजस्क न शचीपतिः शेपुस्तं त्रिदशा सर्वे ब्रह्महेत्यब्रुवच्चादनैः को नाम शपथान् कृत्वा सत्यं दत्त्वा वचः पुनः जिघांसति सुविश्वस्तं मुनिं मित्रस्त्वमागतं देवगोष्ठ्यं सुरोध्याने गन्धर्वाणां समागमे सर्वत्रैव कथा तस्य विस्तारमागमत् किल किं कृतं दुष्कृतं कर्म शक्रेणाद्य विजिगांसता वृत्रं
यदयं निहतः शत्रुः वञ्चयित्वाति साहसात् को नाम वचनं दत्त्वा विपरीतमताचरेत् विना शक्रं हरिं वापि यथायं विनिपातितः एवंविधा कथाचान्याः समाजेष्वभवन् भृशं शुश्रावेन्द्रोऽपि विविधाः स्वकीर्तिर्हानिकारकाः यस्य कीर्तिर्हता लोके दिग्धस्यैव कुजीवितं यं दृष्ट्वा पतिगच्छन्तं शत्रुस्मेरमुखो भवेत् इन्द्रद्युम्नोऽपि जराजर्षिः पतितः कीर्तिसंक्षयात् स्वर्गात् कृतपापोऽसौ पापकृत् किं न पाद्यते स्वल्पेरपराधेऽपि नृपो ययादिपतितः किल नृपकर्कटतां प्राप्तो ब्रह्मशापात् पशोर्योनौ सञ्जातो मकरादिषु विष्णुश्च वामनो भूत्वा याचनार्थं बलेर्गृहे गतः किमपरं दुःखं प्राप्नोति दुष्कृति नरः रामोऽपि वनवासेषु सीताविरहजं बहु दुःखं च प्राप्तवान् घोरं भृगुशापेन भारत ततेन्द्रोऽपि ब्रह्महत्या कृतं प्राप्य महद्भयं न वास्त्यं प्रापगेहेसौ सर्वसिद्धिसमन्विते पपौलोमीतं सपाहीनं दृष्ट्वा प्रोवाच वासवं निःश्वसन्तं भयत्रस्तं नष्टसंज्ञं विचेतसं किं प्रपोद्य भयार्तोऽसि मृतस्ते दारुणो नान्योऽस्ति बलवान् शत्रुः येन चिन्ता परो भवान् इन्द्रोवाच नारादिर्बलवान् मेस्ति न शान्ति न सुखं तथा ब्रह्महत्या भयाद्राज्ञे बिभेमि सततं गृहे न नन्दनं सुखकरं नामृतं न गृहं वनं गन्धर्वाणां तथा गेयं नृत्यमप्सरसां पुनः न त्वं सुखकरा नारी नाना च सुरयोषितः न तथा कामधेनुश्च देववृक्षसुखप्रदः किं करोमि क्व गच्छामि क्व शर्म मम जायते इति चिंता परकांते न लभे सुखमात्मने व्यासोवाच इत्युक्त्वा वचनं शक्रः प्रियां परमगातरं निर्जगाम गृहान् मन्दो मानसं सर्वोत्तमं पद्मनाले न प्राज्ञायत देवेन्द्रः त्वपि भूतश्च कल्मषैः प्रतिच्छन्नो वसत्यप्सु चेष्टमान इवोरगाः असहायस्तुराशाटैः चित्तार्थो विकलेन्द्रियः ततः प्रनष्टे देवेन्द्र ब्रह्महत्या भयार्तिते सुराचिन्तातुराचासान् नुत्पादा च भवन्नत ऋषयः सिद्धगन्धर्वा भयाता च भवन् वृषम् अराजकं जगत्सर्वमपि भूतमुपद्रवैः अवर्षणं तदा जातं पृथिवी क्षीणवैभवा विच्छिन्नस्रोतसो नद्यः शरांस्यनुदकानि वै एवं त्वरा जके जाते देवता मुनयस्तथा विचारे नकुशं शक्रुः बभूव विषयासक्तः पञ्चबाणशराहतः अप्सरोभिर्वृतः क्रीडन् देवोद्यानेषु भारत शक्रपत्नी गुणान् धृत्वा सकमेतां स पार्थिवः ऋषीणाः किमिन्द्राणि नोपगच्छति मां किल भवद्भिश्चामरैः सर्वैः कृतोऽहं वासवस्त्वेह प्रेषयद्वं सुराकामं सेवार्थं मम वैशचीं प्रियं चेन्मम कर्तव्यं सर्वथा मुनयो अमराः अहमिन्द्रोऽद्य देवानां लोकानां च ततेश्वरः आगच्छतु शची मह्यं क्षिप्रं मध्ये निवेशनमिति तस्य वच श्रुत्वा देवादेवर्षयस्तथा गत्वा चिन्तातुरा प्रोचुः पौलोमीं प्रणत कुपितोऽस्मानुवाचेदं प्रेषयद्वं शचीमिह किं कुर्मस्तददीनास्मो येनेन्द्रोऽयं कृतः किल तच्छ्रुत्वा दुर्मना देवी बृहस्पतिमुवाचः रक्ष मां नहुषात् ब्रह्मंस्तवास्मि शरणं गता बृहस्पतिर्वाच न भेतव्यं त्वया देवी नहुषात् पापमोहिता न त्वां दास्याम्यहं वत्से त्यक्त्वा धर्मं सनातनं शरणागतमार्तं च यो ददाति नरातमः स एव नरकं याति यावदा भूतसम्प्लवं स्वस्था भव पृथुश्रोणि न त्यक्ष्वे त्वां कदाचन इति श्रीमद्देवी भागवत महापुराणे 18
सहस्रयां संहितायां षष्ठस्कन्धे इन्द्रस्य पद्मनाल प्रवेशान्तरं नहुषस्य देवेन्द्रपदे अभिषेकवर्णनं नाम सप्तोऽध्यायः। ओं श्रीजगदम्बार्पणमस्तु।